Sri Subrahmanya Bhujangam, Learning Level 3, Stanza 21 to 33. कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्धि भिन्दीति मां तर्जयत्सु। मयूरं समारुह्य माभैरिति त्वं पुरःशक्तिपाणिर्ममायाहि शीघ्रम्। कृतान्तस्य दूतेषु चण्डेषु कोपात् दहच्छिन्धि भिन्दीति मां तर्जयत्सु। मयूरं समारुह्य माभैरिति त्वं पुरःशक्तिपाणिर्ममायाहि शीघ्रम्। प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम्। न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा। प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारम्। न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा। सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः। ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि क्व यामि। सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः। ममान्तर्हृदिस्थं मनः क्लेशमेकं न हंसि प्रभो किं करोमि क्व यामि। अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे। भवद्भक्तिरोधं सदा क्लृप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम्। अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे। भवद्भक्तिरोधं सदा क्लृप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम्। अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः। पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते। अपस्मारकुष्ठक्षयार्षः प्रमेह ज्वरोन्मादगुल्मादिरोगा महान्तः। पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते। दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम्। करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः। दृशिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रम्। करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तु लीना ममाशेषभावाः। मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः। नृणाम् अन्त्यजानामपि स्वार्थदाने गुहाद्धेवमन्यं न जाने न जाने। मुनीनामुताहो नृणां भक्तिभाजाम् अभीष्टप्रदाः सन्ति सर्वत्र देवाः। नृणामन्त्यजानामपि स्वार्थदाने। गुहाद्धेवमन्यं न जाने न जाने। कलत्रं सुता बन्धुवर्गः पशुर्वा नरो वाथ नारी गृहे ये मदीयाः। यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार। मृगाः पक्षिणो दंशका ये च दुष्टाः तथा व्याधयो बाधका ये मदङ्गे। भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल। मृगाः पक्षिणो दंशका ये च दुष्टाः तथा व्याधयो बाधका ये मदङ्गे। भवच्छक्तितीक्ष्णाग्रभिन्नाः सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल। जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ। अहं जातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश। जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनाथ। अहं जातिबालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश। नमः केकिने शक्तये चापि तुभ्यं नमश्छागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। नमः केकिने शक्तये चापि तुभ्यं नमश्छागतुभ्यं नमः कुक्कुटाय। नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनः स्कन्दमूर्ते नमस्ते नमोऽस्तु। जयानन्दभूमन् जयापारधामन् जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो। जयानन्दभूमन् जयापारधामन् जयामोघकीर्ते जयानन्दमूर्ते। जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सुपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः। भुजङ्गाख्यवृत्तेन क्लृप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य। सुपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः। लभेत् स्कन्दसायुज्यमन्ते नरः सः।